नमो नमः। मम नाम आद्या पौडेलः अस्ति। मम पितुः नाम आचार्य माधव पौडेलः अस्ति। मम मातुः नाम श्रीमती रिंकी पौडेलः अस्ति। मम कक्षा पंचमी। मम विद्यालयस्य नाम PM श्री केंद्रीय विद्यालय अपर कैम्प देहरादूनम् अस्ति। अहम् उत्तराखण्डराज्यस्य देहरादूनं जनपदस्य गडीकैम्प क्षेत्रे निवसामि। स्वर्गीय डॉक्टर वाचस्पति मैठाणी स्मृतिमंच द्वारा आयोजितायाम् अखिल भारतीय गीता श्लोकोच्चारण प्रतियोगितायां मम प्रस्तुति अस्ति। गीता श्लोकः। अहं सम्पूर्ण 15 अध्यायस्य पारायणं करोमि। ओम अथ 15 अध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमदश्चाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविद् अधश्चोर्ध्वं प्रसृता तस्य शाखा गुणा प्रविद्धा विषयप्रभाला अधस्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ते तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं मसङ्गशस्त्रेण दृढेन चित्वा ततः फलं तत्परिमार्गितव्यं यस्मिन् घटाना निवर्तन्ति भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रविद्धि प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृद्धकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढा पदमव्ययं तत् न तत् भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातना मनसस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्करमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्राकृतात्मानो नैनं पश्यन्तश्चेतसा यदादित्यगतं चेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यथा चाग्नो तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्तं पचाम्यन्नं चतुर्विधं सर्वस्य चाहं गृहीतन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदेश सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमो पुरुषो लोके शरणशाक्षर एव च सर्वाणि भूतानि कूटक्षुच्चर उच्यते उत्तमपुरुषस्त्वन्यः परमात्मेत्युदारितः यो लोकत्रयमाविश्य बिभर्त्याव्ययेश्वरः यस्माक्षरमतीतोऽहमक्षरादपि तोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमं यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भावत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तस्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तमयोगो नाम 15 अध्यायः। ओम शांति शांति शांति। धन्यवादः। जय श्री कृष्ण।